श्रीदत्तस्तवम् दत्तात्रेयम् महात्मानम् वरदम् भक्तवत्सलम् प्रपन्नार्तिहरम् वन्दे स्मतृगामी सनोवतु दीनबन्धुम् कृपा सिन्धुम् सर्वकारणकारणम् सर्वरक्षाकरम् वन्दे सनोवतु शरणआगत दीनार्ता परित्राण परायणम् नारायणं विभुं वन्दे स्मत्रुगामी सनोवतु सर्वान् अर्थहरं देवं सर्वमङ्गलं मङ्गलं सर्वक्लेशहरं वन्दे स्मत्रुगामी सनोवतु ब्रह्मन्यं धर्मतत्वज्ञं

विपदुद्धरणम् वन्दे स्मतृगामीसनो जन्मसंसारबन्धग्नम् स्वरूपानन्ददायकम् निःश्रेयसपदम् वन्दे स्मरतृगामीसनो जयलाभायशस्कामा दातुर्दत्तस्य यस्तवम् भोगमोक्षप्रदस्येमम् प्रपठेत् सुकृती भवेत् इति श्रीदत्तस्तवम्